सम्मिश्रदेहोऽप्यविषयमनसाम् यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नम् जगदपि तनुभिर्बिभ्रतोऽभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। मालविकाग्निमित्रे चतुर्थाङ्के वयम् अपश्यामः मालविका च तस्याः सखी बकुलावलिका च भूगृहे धारिण्या बद्धे। मम हस्ताङ्गुलीयकदर्शनं विना तयोः मुक्तिः न कर्तव्या इति च समुद्रगृह पालिका माधविका देव्या धारिण्या आज्ञापिता। एतादृशां स्थितौ तयोः विमोचनं तयोः दर्शनं वा कथं कर्तव्यम् इति राज्ञः विदूषकस्य च चिन्ता प्रवृत्ता। तत्र विदूषकः उक्तवान् कोऽपि उपायः अस्ति इति। कः उपायः इति राज्ञा पृष्टे सति अन्यः कोऽपि श्रोष्यति कर्णे कथयामि इति राज्ञः कर्णे सः रहस्यम् उक्तवान्। एवम् उपायं करिष्यामि अस्तु प्रयुज्यतां सिद्धये इति राजा उक्तवान्। एतावत्पर्यन्तम् अस्माभिः अवलोकितम्। तदा तत्र प्रतिहारी प्रविशति। सा वदति देवा प्रवातशयने देवी निषण्णा रक्तचन्दनधारिणा परिजन हस्तगतेन चरणेन भगवत्या कथाभिः विनोद्यमाना तिष्ठति। धारिण्याः चरणे पूजा संवृत्ता। अतः कारणात् सेविका तत्र रक्तचन्दनं लेपयितुं तस्याः चरणं गृहीतवती। एवं सा उपविष्टा। तस्मिन् काले विनोदयितुं समीपे परिव्राजिका वर्तते, वृद्धा परिव्राजिका। सा परिव्राजिका कथाः कथयति। कथाभिः विनोद्यमाना देवी तिष्ठति इति उक्तवती। तदा राजा चिन्तयति अयमेव अवकाशः अस्माकम् उपायस्य प्रयोगाय इति। अतः तस्मात् अस्मत् प्रवेशयोग्यः अयम् अवसरः। भोः गच्छतु भवान्, अहमपि देवीं द्रष्टुम् अरिक्तपाणिः भविष्यामि। तदा देवी द्रष्टव्या, तदा रिक्तहस्तेन न गन्तव्यम्। अतः अरिक्तपाणिः भविष्यामि। उद्यानवनं गत्वा किञ्चित् पुष्पं वा फलं वा गृहीत्वा गच्छामि इति। जयसेनायास्तावत् अस्मद्रहस्यं विदितं कुरु इति राजा वदति। अस्माभिः यः उपायः चिन्तितः तस्मिन् उपाये जयसेना नाम्नी सेविका सापि तत्र मध्ये अपेक्षिता। अतः तया अस्माकम् उपायः कः, किं तन्त्रम् आश्रियते इति सर्वमपि तस्यै विदितं कुरु। एवमेव भवतु इति विदूषकः निष्क्रान्तः। राजा जयसेने प्रवातशयनमार्गम् आदेशय इत इतः देवः इति। तत्र दृश्यते रङ्गे रङ्गमञ्चस्य उपरि शयनस्था धारिणी परिव्राजिका तत्र कथाः कथयन्ती तिष्ठति उपविष्टा। सापि दृश्यते। केचन परिवाराः तत्र वर्तन्ते। तदा देवी वदति भगवती रमणीयं कथा वस्तु, ततस्ततः उत्तरत्र किं जातम् इति।
परिव्राजका वदति देवी अतः परं पुनः कथयिष्यामि अत्र भवान् विदिशेश्वरः सम्प्राप्तः तव भर्ता विदिशेश्वरः विदिशा इति राजधानी तस्मात् विदिशेश्वरः अग्निमित्रः सम्प्राप्तः तस्मात् कथां परस्तात् कथयिष्यामि अहो आर्यपुत्रः अभ्युत्थातुम् इच्छति तदा राजा वदति अलमलम् उपचारयन्त्रणया अन्यस्मिन् काले सः उपचारः भवतु यदा राजा आगच्छति तदा सर्वे उत्तिष्ठन्ति स्वागतं कुर्वन्ति इदानीं तु तव पादे रुजा वर्तते अतः कारणात् उत्थान कष्टं न कर्तव्यम् अनुचितम् अनुचितनूपुरविरहं नार्हसि तपनीय पीठिकालम्बि चरणं रुजापरीतं कलभाषिणी माञ्च पीडयितुम् इदानीं तस्याः चरणे नूपुरं नास्ति चरणे बाधा सञ्जाता खलु तस्मात् नूपुरं नास्ति अनुचितनूपुर विरहं चरणं क्व वर्तते तपनीय पीठिकालम्बी इति तत्र चिकित्सायै पादं कस्याश्चित् अल्पीयस्याः पीठिकायाः उपरि रक्षते तत् तपनीयं तपनीयं नाम सुवर्णं सुवर्णस्य एकं नाम तपनीयम् इति तस्मात् तपनीयपीठिकालम्बे तव चरणम् इदानीम् उत्थानाय पीडयितुं न अर्हसि तया चरणस्य पीडा न कर्तव्या मम च पीडा न कर्तव्या यदि त्वं कष्टेन उत्तिष्ठसि मम हृदयस्य पीडा भवति अतः मां च पीडयितुं नार्हसि जयद्वार्यपुत्रः इति स उपविष्टः एव वदति प्रियेतां देवः इति परिव्राजका वदति परिव्राजकां प्रणम्य उपविश्य च देवी अपि सह्या वेदना एतस्मिन् सन्दर्भे सहसा तत्र रुदन् विदूषकः प्रविशति उपायानुसारेण परित्रायतां भवान् सर्पेण अस्मि दष्टः अहं सर्पेण दष्टोऽस्मि मां परित्रायस्व इति उच्चैः आक्रोशन् प्रविशति विदूषकः कष्टं कष्टं क्व भवान् परिभ्रान्तः इति राजा पृच्छति कष्टं सर्पदंशः कष्टस्य कारणं क्व भवान् गतः कुत्र सर्पेण दष्टः देवीं द्रक्ष्यामीति आचारपुष्पग्रहणाय प्रमदवनं गतोऽस्मि रिक्तपाणिना न द्रष्टव्यमिति पुष्पं किमपि गृहीतुं प्रमदवनं गतोऽस्मि परित्रायताम् इति सः हाधिक अहमेव ब्राह्मणस्य जीवित संशय निमित्तं सञ्जाता इति धारिणी चिन्तयति मम कारणात् मां द्रष्टुं पुष्पेण साकम् आगन्तव्यमिति प्रमदवनं गतः तत्र पुष्पलतायाः मध्ये स्थितः सर्पः एनम् अदशत् अतः अहमेव कारणीभूता अहो इति तस्याः चिन्ता विदूषकः वदति तस्मिन् अशोकस्तवक कारणात् प्रसादिते दक्षिणहस्ते कोटदल निर्गतेन सर्परूपेण कालेन दष्टोऽस्मि साक्षात् यमः एव सर्परूपेण आगत्य माम् अदशत् नन्वेते द्वे दन्तपदे तत्रैव सर्पः अदशत् इति दर्शयति यदा सर्पः दशति तत्र दन्तयोः द्वयोः तत्र चिह्नं भवति तत् चिह्नमपि तत्र दृश्यते नन्वेते दन्तपदे तेन हि
दंशच्छेदः पूर्वकर्म इति श्रूयते। शतावधस्य क्रियतां यत्र दंशः जातः तत्र छेदः कर्तव्यः, रक्तमोक्षणं कर्तव्यं, तथा प्राणाः रक्षणीयाः इति प्राचीनकाले। अतः तत्क्रियताम् इति वदति राजा। परिव्राजिकापि वदति छेदो दंशस्य दाहो वा क्षतेर्वा रक्तमोक्षणम् एतानि दष्टमात्राणाम् आयुष्याः प्रतिपत्तयः। आयुषः रक्षणाय उपायाः एते वर्तन्ते। छेदः कर्तव्यः, रक्तमोक्षणं कर्तव्यं, तेन रक्तेन साकं विषमपि अपगच्छति इति। सम्प्रति विषवैद्यानां कर्म एतत् अस्माभिः कर्तुं न शक्यते। ये विषवैद्याः वर्तन्ते, विशेषज्ञाः, तैरेव एतत् कर्तव्यम्। एवं तर्हि ज्येष्ठेने ध्रुवसिद्धिः शीघ्रम् आनीयताम्। ध्रुवसिद्धिः नाम विषवैद्यः, तस्य सिद्धिः सदा ध्रुवा, अतः ध्रुवसिद्धिः। ध्रुवसिद्धिः क्षिप्रम् आनीयताम् यद्देवः आज्ञापयति। अहो पापेन मृत्युना गृहीतोऽस्मि। विदुषः पापेन मृत्युना अहं गृहीतोऽस्मि। मा कातरो भूः, अविशोऽपि कदाचित् दंशो भविष्यति। सर्वे सर्पाः विषवन्तः इति नास्ति। केचन सर्पाः दशन्ति किन्तु तत्र विषं न भवति, अविषः दंशः भवति। अतः चिन्ता मास्तु इति राजा धैर्यं पूरयति। कथं न भेष्यामि, शिवसिमायन्ति मे अङ्गानि। मम अङ्गेषु शिवसिम इति तादृशी बाधा जायते क्षणे क्षणे। कथं न भेष्य, त्वं वदसि न भेतव्यम् इति, कथं न भेष्यामि, भीतिः भवत्येव इति विदूषकः। दर्शितम् अशुभं विकारेण अवलम्बध्वमेनं देवी वदति। एवं शरीरे अंगानि यदि सिमसिमायितुम् आरभन्ते तर्हि अशुभस्य चिह्नमिदम्। अतः तत्र परिजनान् वदति एवं विदूषकम् अवलम्बध्वं, तस्मै अवलम्बनं दीयताम्। तथा कुर्वन्ति। भोः बाल्यादपि प्रियवयस्योऽस्मि ते, तं विचार्य अपुत्रायाः मे जनन्याः योगक्षेमं वह। मम तु गमनम् इदानीं सिद्धमेव। मम माता एकाकिनी वर्तते, तस्याः अन्ये पुत्राः न सन्ति। अहं तव अग्निमित्रस्य बाल्यादपि मित्रं, अतः मयि गते मातुः अवलम्बनं त्वं भव, तस्याः योगक्षेमं त्वं वह इति प्रार्थयते विदूषकः राजानं। मा भविष्यद् गौतम, स्थिरो भव, अचिरात् त्वां वैद्यः चिकित्सते। तव प्राणाः गच्छन्ति इति चिन्ता न कार्या। वैद्यः चिकित्सते, तदानीं त्वं जीविष्यसि। प्रतिहारी वदति ध्रुवसिद्धिः विज्ञापयति इहैव आनीयतां सः गौतमः इति। रोगी अत्र आनेतव्यः। वैद्यः अत्र आगत्य चिकित्सितुं न शक्नोति। वैद्यस्य समीपे गम्यते चेत् तत्र योग्या चिकित्सा दास्यते, आनीयताम् इति गौतमः। तेन हि वर्षवर प्रगृहीतं येनं तत्र भवतः सकाशं प्रापय इति राजा वदति। वर्षवराः इति वर्तन्ते, अल्पाकाराः सेवकाः वर्षवराः, कुब्जाः। ते तदर्थमेव वर्तन्ते। ते येनं तत्र ध्रुवसिद्धेः समीपं नयन्तु तथा। देवीं विलोक्य भवति जीवेयं वा न वा, यन्मया अत्र भवन्तं सेवमानेन ते अपराधं तन्मृष्यस्व। राज्ञः सेवा कर्तव्या इति कदाचित् मया त्वद्विषये अपराधं देवी,
तद्विषये क्षमा कर्तव्या, अहं तु इदानीं न भविष्यामि। निष्क्रान्तो विदूषकः प्रतिहारी च। प्रकृतिभीरुः तपस्वी राजा वदति, अयं ब्राह्मणः स्वभावेनैव भीरुः भयशाली, तस्य पूर्वमेव भयं वर्तते। ध्रुवसिद्धेरपि यथार्थनाम्नः सिद्धिं न मन्यते। तस्य नामैव ध्रुवसिद्धिः इति। यत् चिकित्सां करोति तत्र सिद्धिः भवत्येव इति कृत्वा तस्य ध्रुवसिद्धिः इति। यथार्थनामा ध्रुवसिद्धिः। तस्यापि सिद्धिम् अयं ब्राह्मणः विदूषकः न मन्यते। किमिदं ततः प्रतिहारी आगच्छति, जयतु जयतु भर्ता ध्रुवसिद्धिः विज्ञापयति उदकुम्भविधानेन सर्पमुद्रितं किमपि कल्पयितव्यं तदन्विष्यताम् इति। ध्रुवसिद्धिः तत्र नागसर्पस्य विषस्य चिकित्सा कर्तव्या। तदर्थं तत्र उदकुम्भः, उदकेन पूरितः कुम्भः उदकुम्भः, तादृश उदकुम्भचिकित्सा कर्तव्या। तादृश उदकुम्भचिकित्सायां नागमुद्रिका अपेक्षिता। तस्मात् नागमुद्रिका काचित् अन्विष्यताम् इति। देवी वदति, इदं सर्पमुद्रितम् अङ्गुलीयकं, तस्याः अङ्गुलीयके नागमुद्रिका वर्तते। तस्मात् इदं सर्पमुद्रितम् अङ्गुलीयकं, पश्चात् मम हस्ते देहि एतत्। इदानीं ग्रहण ध्रुवसिद्धिः दत्वा चिकित्सां कारयित्वा चिकित्सानन्तरम् इदं पुनः आनीय मह्यं दीयताम् इति कृत्वा ददाति। अयमेव उपायः विदूषकस्य। यदि नागमुद्रिका अङ्गुलीयकं लभ्यते तद् दर्शयित्वा तत्र मालविकायाः उगुलावलिकायाश्च विमोचनं भविष्यति। तत् अदृष्ट्वा एते न विमोचितं ये इति राज्ञा उक्तं खलु। तस्मात् प्रतिहारी गृहीत्वा प्रस्थिता नागमुद्रिका। जयसेने कर्मसिद्धौ आशु प्रतिपत्तिम् आनयामि प्रतिहारी प्रतिवदति। यदा कर्मसिद्धिः भविष्यति, चिकित्सायाः फलं भविष्यति, तदा शीघ्रं वार्तां मह्यं प्रापय। यथा देवः आज्ञापयति। परिजनाः वदन्ति, यथा मे हृदयम् आचष्टे तथा निर्विशो गौतमः। मम हृदयम् एवं वदति, गौतमस्य विषभीतिः कापि नास्ति। भूयादेवं राजापि सर्वं ज्ञात्वापि एवं भूयात् भवेत्। प्रतिहारी आगत्य वदति, जयतु देवो भर्ता निवृत्तविषयेको गौतमो मुहूर्तेन प्रकृतिस्थः संवृत्तः। चिकित्सा फलिता, इदानीं गौतमस्य कापि हानिः नास्ति, इदानीं प्रकृत्या स्वस्थः वर्तते। दिष्ट्या वचनीयान् मुक्तास्मि इति देवी वदति। वचनीयं नाम अपवादः। मम अपवादः भवेत्, अस्याः कारणात् ब्राह्मणः मृतः इति, तस्मात् अपवादात् अहं मुक्ता अस्मि। एष पुनः अमात्यो विज्ञापयति, राजकार्यं बहु मन्त्रयितव्यं, दर्शनेन अनुग्रहम् इच्छामि। तदानीं तत्र कश्चन मन्त्री आगतः, तस्य नाम वाहतकः इति। सः वाहतकः विज्ञापयति, राजकार्यं बहु मुख्यं वर्तते, अतः राजा अनुग्रहं करोतु, अहं कञ्चित् संवादं कर्तुम् इच्छामि। गच्छत्वार्यपुत्रः कार्यसिद्धये इति देवी अपि वदति। देवी आतपाक्रान्तो अयं देशः, शीतक्रिया च अस्य रुजः प्रशस्ता, तदन्यत्र नीयतां शयनीयम्। इदानीं यत्र वर्तते तत्र आतपः भवति, अतः यदा चरणे रुजा वर्तते तदा
तस्याः चिकित्सायै शीतं वातावरणम् अपेक्षितम्। अतः तव शयनम् अन्यत्र यत्र आतपः न भवति तादृशप्रदेशं प्रति नीयताम्। बालिकाः आर्यपुत्रवचनम् अनुतिष्ठत इति ते सर्वे ताम् अन्यत्र नयन्ति। जयसेने मम गूढे, जयसेन सर्वं जानाति उपायम्, अतः जयसेने मम गूढेन पथा प्रमदवनं प्रापय इथैतो देवः। जयसेने ननु समाप्तकाम्यो गौतमः, गौतमस्य यदिष्टं सर्वं सञ्जातं खलु, अथ किम् इष्टाधिगमनिमित्तं प्रयोगमेकान्तसाध्यमपि मत्वा सन्दिग्धमेव सिद्धौ कातरम् आशङ्कते हृदयम्। यद्यपि इष्टायाः मालविकायाः अधिगमाय अयं प्रयोगः कृतः, अयं प्रयोगः एकान्तसाध्यः, अवश्यं सफलः भविष्यति इति मया ज्ञायते। तथापि मम हृदयं सन्दिग्धं भवति। सर्वदा कार्यम् एवं क्रियते चेत् अवश्यं फलं भविष्यति इति ज्ञायते, तथापि सन्दिग्धं भवति। कातरम् आशङ्कते हृदयं। तदा विदूषकः आगच्छति। वर्धतां भवान्, सिद्धानि ते मङ्गलकर्माणि। अहं देव्याः अङ्गुलीयकं प्राप्य तद् दर्शयित्वा माधविकया मालविका वकुलावधिके द्वे अपि विमोचिते, तस्मात् मङ्गलं भवतु इति वदति सः। गौतम, क्षुद्रा माधविका, न खलु किञ्चित् विचारितमनया? त्वं तु देव्याः अङ्गुलीयकं गृहीत्वा तत्र गतोऽसि, ते द्वे मोचयितव्ये इति, किन्तु तया बुद्धिमत्या प्रश्नः कर्तव्यः आसीत्, किमर्थं नागमुद्रिकाङ्गुलीयकं देव्या भवत्सकाशेन प्रेषितं? यदि ते द्वे मोचयितव्ये तर्हि देव्याः एव परिजनः वर्तते खलु, सः परिजनः प्रेषणीयः। विदूषकः किमर्थं प्रेषितः इति तया प्रष्टव्यमासीत्। किमपि अपृष्ट्वा सा तयोः विमोचनं कृतवती वा? विदूषकः वदति, देव्याः अङ्गुलीयकमुद्रां दृष्ट्वा कथं विचारयति? न खलु मुद्रामधिकृत्य ब्रवीमि, एतयोर्द्वयोः किन्निमित्तो मोक्षः? किं वा देव्याः परिजनम् अतिक्रम्य भवान् सन्दिष्टः इत्येव मनया प्रष्टव्यम्। तया एतादृशः प्रश्नः कर्तव्यः आसीत्। देव्याः परिजनम् अतिक्रम्य वर्जयित्वा भवान् किमर्थं सन्देशः कृतः इत्येव मया प्रष्टव्यम्। ननु पृष्टोऽस्मि, सा एवम् अपृच्छत। पुनः मन्दस्य मे तस्मिन् प्रत्युत्पन्ना मतिः। यदा सा प्रश्नं कृतवती, यद्यपि मम बुद्धिः मन्दा, तथापि तस्मिन् काले प्रत्युत्पन्नमतिः अहं सञ्जातः। तस्मिन् समये एव समयस्फूर्त्या मया उत्तरम् उक्तं। कथ्यताम्। किम् उक्तं तत् कथ्यताम्। भणितमया एवम् उक्तं मया, देवचिन्तकैः विज्ञापितो राजा। देवचिन्तकाः ज्योतिषिकाः, दैवचिन्तकाः ज्योतिषिकाः। ज्योतिषिकैः राजा अग्निमित्रः विज्ञापितः। सोपसद्गम्बो नक्षत्रं, तत्रे कस्यचित् अनिष्टस्य ग्रहस्य दर्शनं वर्तते, उपसर्गः वर्तते। सोपसर्गम्बो नक्षत्रं तत् अवश्यं सर्वबन्धनमोक्षः क्रियताम् इति। एतादृशेषु सन्दर्भेषु राज्ञः क्षेमाय, राज्ञः शुभाय ये ये कारागृहेषु बद्धाः
तेषां सर्वेषामपि मोक्षणं कर्तव्यम् इति ज्योतिषिकाः राजानम् अवदन् अतः मां प्रेषितवन्तः। ततस्ततः तच्छ्रुत्वा देव्याः इरावत्याः चित्तं रक्षन्त्या राजा किल मोचयति इत्यहं सन्दिष्टः। तत्र राजा मोचयति, केवलं देवी मोचयति, राजा मोचयति। अतः राज्ञः सखा विदूषकः प्रेषितः इति कृत्वा अहं प्रेषितः इति मालविकायै मया कारणं निवेदितं। तस्मिन्नेव काले राजा सन्तोषेण विदूषकम् आलिङ्गति परिष्वज्य, दुर्योहं खलु तव न हि बुद्धिगुणेनैव सुहृदाम् अर्थदर्शनम् कार्यसिद्धिपथः सूक्ष्मः स्नेहेनापि उपलभ्यते। सर्वदा कार्यसिद्धिः बुद्धिगुणेन भवति इति नास्ति। यद्यपि बुद्धिमन्तः बहवः भवन्ति, तथापि बुद्धिगुणेन साकं मैत्री अपि अपेक्षिता। यदि मैत्री वर्तते कार्यसिद्धिः, अतः गौतम तव मैत्री मयि वर्तते, स्नेहः मयि वर्तते, तस्मात् अत्र कार्यसिद्धिः जाता। परतां भवान् समुद्रगृहे सखी सहितां मालविकां स्थापयित्वा अत्र भवन्तं प्रत्युद्गतोऽस्मि। तां भूमिगृहात् विमोच्य समुद्रगृहे सखी सहितां तां स्थापयित्वा अहम् आगतः। त्वं त्वरया तत्र गत्वा मालविकां पश्य, अहमेनां सम्भावयामि, गच्छाग्रतः, एतु भवान् इदं समुद्रगृहं। राजा तत्र वयस्य एषा कुसुमावचयं व्यग्रहस्ता सख्यास्ते इरावत्याः परिचारिका चन्द्रिका सन्निकृष्टम् आगच्छति। इतस्तावतावां भित्तिगृहे भित्तिगूढौ भवावः। अनयोः दुर्दैवात् मालविकां द्रष्टुं राजा च विदूषकश्च गच्छतः। तस्मिन्नेव काले अन्यस्याः राज्ञ्याः इरावत्याः सखी निपुणिका तत्र पुष्पावचयार्थम् आगता। सा तत्र वर्तते। यदि अनयोः प्रवेशं तत्र जानाति तदा शीघ्रमेव तत्र गत्वा इरावत्यै निवेदयति, पुनः इरावती तदा आगत्य कलहं करिष्यति। अतः राजा वदति आवां भित्तिगूढौ भवावः। भित्तेः पश्चात् स्थित्वा यथा निपुणिका आवां न पश्येत तथा करिष्यावः। अहो कुम्भीलकैः कामुकैश्च परिहरणीया खलु चन्द्रिका। तस्याः इरावती सेविकायाः नाम चन्द्रिका इति। कुम्भीलकैः, कुम्भीलकः चोरः, कुम्भीलकैः कामुकैश्च चन्द्रिका परिहरणीया। यदा यदि चन्द्रिका वर्तते तेषां दर्शनं सर्वेषां भविष्यति, ग्रहीष्यन्ति। चन्द्रिकाम् अपवाद्य दूरीकृत्य तैः स्वकार्यं कर्तव्यम्। तथा भित्तेः गूढौ तिष्ठतः राजा वदति गौतम कथं ते सखी मां प्रतिपादयति येनं गवाक्षमाश्रित्य विलोकयावः। वातायनं गवाक्षं स्यात् इति वर्तते। विण्डो इति आङ्ग्लभाषायां कथ्यते खलु, तद् वातायनं, तस्य गवाक्षम् इति अन्यत् नाम। गोः
अक्षि अक्षिवत् तत् वर्तते इति कृत्वा गवाक्षम् इति। तस्मात् ये गवाक्षमाश्रित्य विलोकयिष्यामः तत्र मालविका किं करोति इति। तथा तत्र मालविका मुकुलावलिका च रङ्गस्य उपरि तथा दृश्यते। सखी प्रणमभर्तारम् इति गोकुलिका वदति। नमस्ते नमस्ते। शङ्के प्रतिकृतिं मे निर्दिशति इति। गोकुलावलिका मां न दृष्टवती, अपि तु मम प्रतिकृति चित्रप्रतिकृतिः वर्तते, तद्विषये वदति मुकुलावलिका। सहर्षं द्वारमवलोक्य हला मां विप्रलम्बयसि, भर्तारं वन्दस्व इति मुकुलावलिका उक्तवती। मालविका साक्षात् अग्निमित्रः तत्र आगतः इति चिन्तयित्वा द्वारं पश्यति, तत्र कोऽपि नास्ति, न कोऽपि आगतः। मां विप्रलम्बयसि, मां वञ्चयसि किम्? राजा तथा दूरे तत्सर्वं दृष्ट्वा गवाक्षेण दृष्ट्वा वदति, हर्षविषादाभ्याम् अत्र भवत्याः प्रीतोऽस्मि। तस्यां मालविकायां प्रथमं हर्षः उद्गतः। भर्तारं प्रणम इति उक्तवती मुकुलावलिका, साक्षात् राजा आगतः इति कृत्वा हर्षः। तदनन्तरं द्वारे पश्यति, न कोऽपि आगतः। तदानीं विषादः, मां विप्रलम्बयसि इति। हर्षश्च विषादश्च इति उभौ तस्याः मुखे दृष्टौ। तं भावद्वयं दृष्ट्वा अतीव हर्षः मम जायते। सूर्योदये भवति या सूर्यास्तमये च पुण्डरी तस्य वदनेन सुवदनायाः ते समवस्थे क्षणादूते। सूर्योदये पूर्वस्यां दिशि सूर्यः उदयते, तदानीं कमलं विकसति। सायंकाले सूर्यः अस्तं गच्छति, तदा कमलं पुनः निमीलितं भवति। एत विकसनं निमीलनम् इति द्वयमपि क्षणमात्रेण मालविकायाः मुखे जातम्। एकस्मिन् क्षणे तस्याः सन्तोषेण विकासः जातः, अपरस्मिन् क्षणे राजा नास्ति इति कृत्वा सङ्कोचः, निमीलनं जातम्। तत्र अन्तः वदति, नन्वेष चित्रगतो भर्ता, भर्तारं प्रणमा इति मया उक्तं, न साक्षात् भर्ता अपि तु चित्रगतः भर्ता वर्तते, तं प्रणमा इति मया उक्तम्। जयतु भर्ता इति वदति। हला तदा सम्मुखस्थिते भर्तृरूपे न तथा वितृष्णास्मि यथा अद्य विभावितो मया चित्रगतः अवितृष्णदर्शनो भर्ता। मालविका वदति, पूर्वं साक्षात् भर्ता दृष्टः नृत्यवेलायां, तदनन्तरं दोहदवेलायाम् इति उभयोः समयोः साक्षात् भर्ता दृष्टः। किन्तु तदानीं लज्जया मया सः सम्यक् न दृष्टः। इदानीं तु चित्रे वर्तते, अतः लज्जां विना यावत् तृष्णा तृप्यति तावत्पर्यन्तं मया अद्य दृष्टः। विदूषकः वदति, श्रुतं भवतः, तत्र भवति चित्रे यथा दृष्टे न तथा दृष्टो भवान् इति मन्त्रयति। चित्रे सम्यक् दृष्टवती, इदानीं सन्तोषः जातः इति वदति। त्वां यदा साक्षात् दृष्टवती तदानीं तावत् सन्तोषः तस्याः न जातः इति अभिप्रायः। मुधा इदानीं मञ्जूषेव रत्नभाण्डं यौवनगर्वं वहसि। तव गर्वः वर्तते, चित्रे
कोऽपि भावः भवति, किन्तु साक्षात् राजनि स्थिते तत्र यौवनगर्वः रूपविशेषः सर्वं वर्तते इति त्वं भावयसि, तत् मुधा व्यर्थमेव। सा तु भवन्तं चित्रगतं दृष्ट्वैव अधिकं सन्तोषं प्राप्तवती। अतः तव यौवनगर्वः कथं वर्तते इति चेत्, मञ्जूषेव रत्नभाण्डम्, मञ्जूषा पेटिका, तत्र रत्नभाण्डं वर्तते, किन्तु मञ्जूषायाः को विशेषः भवति? मञ्जूषायाः सन्तोषोऽपि न भवति, असन्तोषोऽपि न भवति। तथैव तव यौवनगर्वः यः वर्तते सः व्यर्थ एव इति विदूषकः राज्ञे वदति। राजा सखे तथा न, कुतूहलवानपि निसर्गशालीनः स्त्रीजनः, स्त्रीणामयं स्वभावः, यद्यपि कुतूहलं वर्तते दर्शने तथापि शालीनता लज्जालुता वर्तते। तस्मात् साक्षात् यदा भर्ता दृश्यते तदानीं न पश्यन्ति। पश्य, कार्त्स्येन निर्वर्णयितुं च रूपम् इच्छन्ति तत्पूर्वसमागमानां न च प्रियेषु आयतलोचनानां समग्रवृत्तीनि विलोचनानि। यद्यपि ते द्रष्टुम् इच्छन्ति तथापि ते स्त्रीणां विलोचनानि भर्तरि समग्रदृष्टिः न भवन्ति लज्जायाः कारणात् एव। एतावदेव तत्र मम यौवनगर्वः व्यर्थः इति भावना नास्ति। मालविका वदति, सखी का एषा पार्श्वपरिवृत्तमुखेन भर्त्रा स्निग्धया दृष्ट्या निध्यायते। चित्रे, तस्मिन् चित्रे पार्श्वे इरावती वर्तते, इरावत्यां तस्य नयने अतीव लग्ने, इयं का इति पृच्छति। नन्वियं भर्तुः पार्श्वगता इरावती। सखी अदक्षिणैव भर्ता मे प्रतिभाति, यः सर्वं देवीजनम् उज्जित्वा एकस्याः मुखे बद्धलक्ष्यः। तत्र धारिणी वर्तते, अन्याः अग्निमित्रस्य प्रियाः सन्ति स्त्रियः, सर्वाः ताः उज्जित्वा वर्जयित्वा केवलं चक्षुः इरावत्यामेव दर्शयति। तस्य तादृश सर्वेषाम् उपस्थितौ दाक्षिण्येन सर्वत्र दृष्टिः प्रसारणीया, एकस्यामेव प्रसारयति खलु। मुकुलावलिका वदति, चित्रगतं भर्तारं परमार्थतः संकल्प्य असूयति। अस्याः मालविकायाः मनसि असूया जाता। इरावत्यां राजा तथा बद्धदृष्टिः इति कृत्वा, भवतु क्रीडिष्यामि, अनया साकं किञ्चित् चेष्टां कृत्वा क्रीडां करोमि, तस्याः असूयां वर्धयिष्यामि। सखी भर्तुः वल्लभा एषा, तत्र वर्तन्ते अन्याः राज्ञः, किन्तु भर्तुः अतीव प्रीतिपात्रीभूता इयं इरावती, अतः एव तत्र सः बद्धलक्ष्यः। ततः किमिदानीम् आत्मानम् आयासयिष्यामि। सा तस्याः वल्लभा, तस्यामेव बद्धदृष्टिः, मया पुनः राज्ञी प्रीतिं वहन्त्या एतत् सर्वं क्रियते, वृथा मम आयासः, एतत् परित्यजामि। सखे पश्य, भ्रूभङ्गभिन्नतिलकं स्फुरिताधरोष्टं सासूयमाननम् इतः परिवर्तयन्त्या कान्तापराधकुपितेषु अनया विनेतुः सन्दर्शितेव ललिताभिनयस्य शिक्षा। एकस्मिन्नेव क्षणे
अनया मालविकया यदा मुखम् अन्यत्र कृतं स्फुरिताधरोष्ठं भावनायाः उत्कण्ठया तस्याः अधरे स्फुरणं दृश्यते, किञ्चित् चलनं दृश्यते। अतः स्फुरिताधरोष्ठं सासूयम् असूयया सहितम् आननम् इतः परिवर्तयन्त्या कान्तापराध कुपितेषु अनया विनेतुः संदर्शितेव ललिताभिनयस्य शिक्षा। तादृश ललिताभिनयः असूयां दर्शयितुं नर्तक्या कथम् अभिनयः कर्तव्यः इति अनया संदर्शितम्। विदूषिकः अनुनयसज्जः इदानीं भव, तां तस्याः असूया सज्जाता इरावत्यां तव वल्लभत्वम् इति, अतः कारणात् ताम् अनुनयं कर्तुं सज्जो भव। मालविका वदति आर्य गौतमोऽपि अत्रैव सेवते येनां। तत्र चित्रे गौतमः अपि वर्तते, विदूषिकः अपि वर्तते। गौतमस्य किं, राजा यस्यां प्रीतिं दर्शयति तस्याः सेवां करोति। विदूषकः तदा अग्निमित्रस्य इरावत्यां प्रेम आसीत्, अतः इरावत्याः सेवामेव कुर्वाण इव तत्र तिष्ठति। न खलु कुपिता इदानीं त्वं कुकुलवावलिका पृच्छति, चिरं कुपितामेव मां मन्यसे, एष प्रत्यानीयते कोपः। तदा राजा पुरस्तात् आगच्छति, आगत्य प्रत्यक्षीभूत्वा वदति कुप्यसि कुवलयनयने चित्रार्पितचेष्टया किमेव मयि ननु तव साक्षादयमहम् अनन्यसाधारणो दासः। अहं तव अनन्यसाधारणः दासः इति मालविका प्रतिवदति। अहं प्रत्यक्षे एव तिष्ठामि। जयतु भर्ता, कथं चित्रगतो भर्ता मया असूयितः इति मालविकायाः चित्रगतः भर्ता तस्मिन् असूया दर्शिता, वस्तुतः अत्र अन्यथा वर्तते। किं भवान् उदासीन इव दृश्यते? अविश्वसनीयत्वात् सख्यास्तव तत्र मा तावत् अत्र भवत्यां कथं तव अविश्वासः? श्रूयताम्। पथि नयनयोः स्थित्वा स्वप्ने तिरो भवति क्षणात् सरति सहसा भाग्योर्मध्यं गतापि सखी तव मनसि रुजा क्लिष्टस्य एवं समागम मायया कथमिव सखे विस्रब्धं स्यात् इमां प्रति मे मनः। स्वप्ने नयनयोः पति तिष्ठति मालविका, किन्तु क्षणात् तिरो भवति, अदृश्या भवति। स्वप्ने दृश्यते, पुनः अदृश्या भवति। बाह्वोः मध्यं गतापि सहसा दूरे गच्छति। मनसि रुजा क्लिष्टस्य एवं समागम मायया, समागम मायां करोति, वस्तुतः न लभ्यते। अतः कथमिव सखे विस्रब्धं स्यात् इमां प्रति मे मनः। अस्यां मालविकायां मम मनः कथं विस्रम्भवत् भवेत्। मुकुलावलिका वदति सखी बहुशः किल भर्ता विप्रवृत्तः तत् त्वया आत्मा विश्वसनीयः क्रियताम्। सखी मम पुनः मदभाग्यायाः स्वप्नसमागमोऽपि भर्तुः दुर्लभः आसीत्। राजा वदति स्वप्ने सा आगत्य क्षणात् दूरी भवति। मम तु स्वप्नेपि सः न लब्धः। तस्य एव उत्तमं। सः कनिष्ठपक्षे स्वप्नेषु मां पश्यति स्म। मम तु स्वप्नेपि तस्य दर्शनं न जातम्। भर्ता
कथयतु अस्याः उत्तरम्। उत्तरेण किम् आत्मैव पञ्चबाणाग्निसाक्षिकम् तव सच्चै मया दत्तः न सेव्यः सेवितारः अनुगृहीतास्मि। तदा विदूषकः अतीव बुद्धिं दर्शयति। राजा वर्तते, मालविका वर्तते, यदि मम च वकुलावल्याश्च अत्र उपस्थितिः भवति तदा तयोः परस्पर प्रेम प्रदर्शनस्य अवकाशः न भवति। अतः केनापि निमित्तेन केनापि व्याजेन इतः गन्तव्यम्। अतः वदति वकुलावलिके एष बालाशोकवृक्षस्य पल्लवानि लङ्घयति हरिणः एहि निवारयाव येन। तत्र कोऽपि हरिणः मृगः बालाशोकस्य पल्लवानि खादितुम् इच्छति, अतः तं निवारयितुम् आवां गच्छाव आगच्छ इति वकुलावलिका व्याजेन तत्र नयति। वयस्य एवमेव अस्मिन् रक्षणीये अवहिते त्वया भवितव्यम्। एवमपि गौतमः सन्दिश्यते, एतत् सर्वं मह्यं न वक्तव्यं, मया स्वयं ज्ञायते। आर्या गौतम, अहम् अप्रकाशे तिष्ठामि, त्वं द्वाररक्षको भव इति। किन्तु तत्र द्वारस्य समीपे विदूषकः गच्छति। तस्य स्वभावः यत्र अनुकूलम् आसनं लभ्यते सम्यक् शयनं करोति, अतः तस्य निद्रा। इदं तावत् स्फटिक स्थलमाश्रितो भवामि, अहो सुखस्पर्शता शिला विशेषस्य इति कृत्वा निद्रायाः इदं स्थलम् अतीव अनुकूलम् इति निद्रामेव प्रारभते। अन्तः राजा मालविकां प्रति वदति, विसृज सुन्दरी सङ्गमसाध्वस नरुचिरात् प्रभृति प्रणयोन्मुखे परिग्रहाण गते सहकारतां त्वम् अतिमुक्तलता चरितं मयि। तत्र सहकार तरुः अतिमुक्तलता, त्वम् अतिमुक्तलतायाः आचरणं मयि दर्शय। देव्याः भयेन आत्मनोऽपि प्रियं कर्तुं न पारयामि। अयि न भेतव्यम्, न भेतव्यम्, धारिण्याः न भेतव्यम्। मालविका वदति, यो न बिभेति समया भड्डिनी दर्शने दृष्टसामर्थ्यः पटवेश्याः समीपे राजा वर्तते, तदा धैर्यं दृष्टमेव, न भेतव्यमिति महाप्रति वदति। राजा वदति, केवलं दाक्षिण्येन, दाक्षिण्यं नाम बिम्बोष्टि वैदिकानां कुलव्रतं तन्मे दीर्घाक्षी ये प्राणाः ते त्वदाशः निबन्धनः। तत्र केवलं दाक्षिण्येन तथा कृतवान् अस्मि, किन्तु वस्तुतः मम प्राणाः त्वदाशः निबन्धनाः वर्तन्ते। तत् अनुगृह्यतां चिरानुरक्तो जनः। एवम् अनिनोः स्थितयोः अकस्मात् तत्र इरावती निपुणिका च आगच्छत। का गतिः जाता मालविकायाः, का गतिः जाता वकुलावलिकायाः, किं देवी धारिणी मम वचनानुसारेण तयोः बन्धनं कृतवती वा न वा इति इरावत्याः मनसि सन्देहः। तत् परीक्षितुम् आगच्छति तत्र इरावती। अंजे निपुणिके, सत्यं त्वं परिगतार्थ चंद्रिकया समुद्रग्रह आलिन्दशयितः एकाकी आर्यगौतमो दृष्टः इति। तत्र समुद्रशयनस्य समीपे, गृहस्य समीपे आलिन्दे, कन्नड भाषायां जगुली इति कथयन्ति। वृक्षस्य पुरस्तात्
तस्य आलिन्दम् इति संस्कृतभाषायां नाम। आलिन्दे अयं गौतमः सुखसहितः वर्तते इति वार्ता लब्धा, अपि तत् सत्यम्? अन्यथा कथं भट्टिन्यै विज्ञापयामि? यदि न सत्यं कथं तुभ्यं भट्टिन्यै राज्ञै कथम् अहं निवेदयामि इति निपुणिका वदति। तेन हि तत्रैव गच्छामः। संशयात् मुक्तम् आर्यपुत्रस्य प्रियवैश्यं प्रष्टुञ्च तत्रैव गत्वा विचारयामः। आर्यपुत्रस्य प्रियवैश्यः तं सः वर्तते वा न वा, का वार्ता इति पृच्छावः। सावशेषमेव भट्टिन्याः वचनं। वचनवेलायां संशयान्मुक्तम् आर्यपुत्रस्य प्रियवैश्यं प्रष्टुञ्च इति उक्तवती। तस्मात् वचनं न सम्पूर्णं, सावशेषम् इति प्रतिभावति। चित्रगतम् आर्यपुत्रं प्रसादयितुं च तत्र अन्यत् कार्यं वर्तते। आर्यपुत्रस्य अग्निमित्रस्य चित्रं वर्तते खलु, तत्र तं प्रसादयितुं प्रसन्नीकर्तुम्। अथेदानीं कथं नु भर्ता एवम् अनुनीयते? मुग्धे यादृशः चित्रगतो ननु तादृश एव अन्यसङ्क्रान्तहृदयः आर्यपुत्रः। केवलम् उपचारातिक्रमं प्रमार्जितुम् अयम् आरम्भः। चिन्तयितो भट्टिनी तदा प्रविश्य चेटी वदति, जयतु भट्टिनी भट्टिनी, देवी भणति न मे मत्सरस्य एष कालः। तव खलु बहुमानं वर्धयितुं वयस्यया सह निगडबन्धने कृता मालविका इति धारिण्याः सन्देशः इरावतीं प्रति। यदि पुनः मन्यसे आर्यपुत्रस्य प्रियं कर्तुं तथा करोमि तत्तवेष्टं तन्मे भण इति। यदि अन्यथा करोमि इति त्वं भावयसि, तव इष्टं किं तत् मे भण, तथैव करिष्यामि इति। नागरिके विज्ञापय देवी, तावयं भट्टिनीं नियोजयितुं परिजन निग्रहेण दर्शितो मयि अनुग्रहः, कस्य वा प्रसादेन अयं जनो वर्धते तथा इति कृत्वा सा निष्क्रान्ता। निपुणिका वदति, भट्टिनी एषः द्वारदेशे समुद्रगृहस्य विपणिगत इव बलिवर्धः आर्यगौतमः आसीन एव निद्रायते। समुद्रगृहस्य द्वारदेशे अयम् उपविश्यैव निद्रां करोति आर्यगौतमः। कः इव? विपणिगत इव बलिवर्धः इति। विपणिः पण्यवीथिका, मार्केट् इति कथ्यते, तस्याः विपणिः इति नाम। तत्र बलिवर्धः वृषभः यथेच्छं खादति। तत्र शाकानि फलानि यद्यत् दूरे क्षिप्यते तत्सर्वं खादति। अतः तस्य बलिवर्धस्य अतीव सुखनिद्रा। एवमेव अयम् आर्यगौतमः विपणिगत इव बलिवर्धः अयम् आर्यगौतमः अत्र निद्राति। अध्याहितं न खलु सावशेषो विषविकारो भवेत्। सा चिन्तयति, अस्माभिः वार्ता श्रुता, गौतमस्य सर्पदंशः जातः इति, ततः चिकित्सा जाता इति। तथापि किञ्चित् विषं तस्य शरीरे भवति, अतः कारणात् सः निद्रायते। सर्पदष्टाः विषवन्तः अतीव निद्रां कुर्वन्ति। तस्मिन् काले सः रोगी यथा निद्रां न कुर्यात् तथा रक्षितव्या। यदि निद्रां गच्छति तर्हि निद्रायामेव अन्तः भविष्यति। तथा वर्त अत्याहितं
ओहो तस्य किं जातम् इति निपुणिका वदति तथा प्रसन्नमुखवर्णो दृश्यते मुखे विषलक्षणं किमपि नास्ति प्रसन्नमुखलक्षणं अपि च ध्रुवसिद्धिना चिकित्सितः सः न साधारणः विषवैद्यः अतीव श्रेष्ठः विषवैद्यः तेन चिकित्सितः इति चेत् अस्य कापि विपत्तिर्नास्ति विदूषकः निद्रायमान एव उत्स्वप्नायते तत्र स्वप्नं पश्यति स्वप्ने किं वदति अति मालविके इति तां निपुणिका वदति श्रुतं भट्टिन्या श्रुतं खलु कस्य एष आत्मनियोगसम्पादने विश्वसनीयो हताशः अस्तु इरावत्याः गृहम् आगत्य भोजनमोदकानि यथावत् प्राप्य भुक्त्वा भुक्त्वा आयुष्मती त्वं जीवा इति सर्वं वदति आशीर्वादं करोति अत्र तु स्वप्ने भवति मालविके इति तामेव ध्यायति सर्वकालम् इत एव स्वस्तिवाचन मोदकैः कुक्षिं पूरयित्वा साम्प्रतं मालविकां स्वप्नयति विदूषकः स्वप्ने एव वदति इरावतीम् अतिक्रान्ता भव इरावतीम् अतिक्रम्य त्वमेव विजयस्व इति स्वप्ने एवमेव उत्स्वप्नः इरावतीम् अतिक्रामन्ती भव एतद् अत्याहितम् इमं भुजङ्गभीरुं ब्रह्मबन्धुम् अनेन भुजङ्गकुटिलेन आत्मनो दण्डकाष्ठेन सम्भ्रान्तरिता भीषयिष्यामि अयम् अतीव दुष्टः अयं ब्राह्मणः अतः अयं पूर्वमेव भुजङ्गात् सर्पात् भीतः मम काष्ठं तत्र वाकिंग स्टिक् इति कथ्यते तादृशं काष्ठं भुजङ्गवत् कुटिलं वर्तते एतदेव उपयुज्य येनम् इदानीं भीषयिष्यामि यथा भीतो भवेत् तथा करिष्यामि अर्हत्येष कृतघ्नः उपद्रवस्य तथा कुरु उपद्रवं कुरु एष कृतघ्नः तस्मात् अस्य एतादृशी दण्डना युज्यते निपुणिका दण्डकाष्ठं विदूषकस्य स्वप्नायमानस्य उपरि पातयति अविधा अविधा भो वैश्य सर्पो मे उपरि पतितः मम उपरि सर्पः एव पतितः इति सर्प एव पुनः आगतः इति सः भ्रान्तो भवति राजा मालविकायाः समीपे स्थितः सहसा विदूषकस्य समीपे आगत्य वदति सखे न भेतव्यं न भेतव्यं मालविका वदति भक्तः मातावत् सहसा निष्क्राम सर्प इति भण्ड्यते सर्पः इति वदति त्वं तत्र मागमः तस्याः भीति राज्ञः कोऽपि अपायः भवेत् इति इरावती एतत् सर्वं दृष्ट्वा वदति हाधिक् हाधिक् भर्ता इति एव तावत् विदूषकः पश्यति दण्डकाष्ठं कथं दण्डकाष्ठमेतत् अहं पुनर्जाने यन्मया केतकी कण्टकैः दंशं कृत्वा सर्पस्य उपरि ऐषः कृतं तन्मे फलितमिति पूर्वं किं कृतवान् तस्य सर्पदंशः जातः इति सन्दर्शयितुं केतकी वृक्षस्य केतकी पुष्पं दृष्टं खलु तस्य अन्ते सूजीवत् अग्रं भवति तादृश अग्रेण चिह्नद्वयं कृत्वा सर्पदंशः इति मया दर्शितम् अतः सर्पः प्रतीकारं कर्तुम् इदानीम् अत्र आगतः इति मया भयं प्राप्तम्
फलितमिति। मुकुलावलिका तत्र आगच्छति। मा तावत् भर्ता प्रविशतु, इह कुटिलगतिः सर्प इव दृश्यते इति मुकुलावलिका अपि वदति। राजानं सहसा उपसृत्य इरावती तत्र मध्ये प्रविशति। अपि निर्विघ्नमनोरथो दिवासङ्केतः मिथुनस्य मिथुनं स्त्रीपुंसौ मिथुनं द्वन्द्वम् इति कथ्यते। मिथुनस्य दिवासङ्केतः दिवसकाले जातः सङ्केतः अपि निर्विघ्नः सञ्जातः। सर्वे इरावतीं दृष्ट्वा सम्भ्रान्ताः। प्रिये, अपूर्वोऽयम् उपचारः, कदापि एवं त्वम् एवं न उक्तवती, किमर्थम् एवं मिथुनम् इति दिवासङ्केतः इति एतत् सर्वं वदसि? मुकुलावलिके दिष्ट्या दूत्यभिसारविषया सम्पूर्णा ते प्रतिज्ञा। मुकुलावलिके त्वया अभिसारे दूतीत्वं प्राप्तया या प्रतिज्ञा कृता सा सफला सञ्जाता। प्रसीदतु भट्टिनी, दर्दुरा व्याहरन्ति इति किं देवः पृथिव्यां वर्षितुं स्मरति? यदा वृष्टिः सम्यक् भवति तदा तत्र मुण्डूकाः उत्पद्य शब्दं कुर्वन्ति। किन्तु मुण्डूकशब्दः भवति इति कृत्वा देवः न वर्षति। एवं मम कार्यस्य अस्य च सम्बन्धः नास्ति। मा तावत् भवत्याः दर्शनमात्रेण अत्र भवान् प्रणिपातलङ्घनं विस्मृतः। भवती पुनरद्यापि प्रसादं न गृह्णाति। पूर्वस्मिन् सन्दर्भे इरावत्याः प्रणिपातं कर्तुं नमस्कारं कर्तुं राजा उद्यतः, किन्तु तदानीं तत् सफलं न जातं। त्वं तथैव गतवती कोपेन। सः कोपः इदानीमपि अनुवृत्तो वा? किमर्थं कोपेन वदसि? कुपिता इदानीम् अहं किं करिष्यामि? मम कोपस्य फलं नास्ति। यावत्पर्यन्तं राज्ञः मयि प्रीतिरासीत् तावत्पर्यन्तं मम कोपस्य फलं वर्तते। इदानीं तस्य हृदयम् अन्यत्र सङ्क्रान्तं। मम कोपस्य किं फलं वर्तते? मम कोपः व्यर्थः। एवमेतत् अस्थाने कोपः इति अनुपपन्नं। मयि कोऽपि अपराधः नास्ति, तथापि तव कोपः भवति चेत् एतत् अनुपपन्नम् उपपन्नं न भवति। इरावती, तथा हि तदा मुखं वरतनु कारणादृते तवागतं क्षणमपि कोपपात्रताम् अपर्वणि ग्रहकलुषेन्दुमण्डला विभावरी कथया कथं भविष्यति? इंदुमण्डलम् आकाशं प्रति कदा ग्रहकलुषं भवति? ग्रहेण, अन्येन ग्रहेण, राहुणा केतुना वा कदा ग्रस्तं भवति चन्द्रमण्डलं? पर्वणि एव, अमावास्यायां पूर्णिमायाम् एव, अन्यस्मिन् दिने न भवति। एवम् इदानीं तव कोपस्य अयं कालः नास्ति, तथापि तव मुखे कोपः दृश्यते। कथमिदम् इति राजा पृच्छति। अस्थाने इति सुष्ठुं व्याकृतम् आर्यपुत्रेण। अस्थाने कोपः इति योग्यमेव उक्तम्।
अन्य संक्रांतेषु अस्माकं भागधेयेषु यदि पुनः उप्येयं ततो नन्वहं हास्या भवेय। मम भाग्यम् एतावत्पर्यन्तम् आसीत्, इदानीं मम भाग्यम् अन्यत्र संक्रान्तम्। इदानीमपि यदि अहं कोपं करिष्यामि जनाः मां प्रति हसिष्यन्ति, अहं हास्या भवेयम्। त्वम् अन्यथा कल्पयसि, अहं पुनः सत्यमेव कोपस्थानं न पश्यामि। कुतः? नार्हसि कृतापराधोऽपि उत्सवदिवसेषु परिजनो बन्धम् इति मोचिते मयैते प्रणिपतितुं माम् उपागते च। कश्चन परिजनः अपराधं कृतवान्, कृतापराधोऽपि परिजनः उत्सवदिनेषु बन्धनं नार्हति। तादृश उत्सवदिनेषु सर्वेषां बन्धमोचनं कर्तव्यम्। एवं चिन्तयित्वा मया एते द्वे मोचिते। एवं बन्धमोक्षः प्राप्तः इति बकुलावलिका मालविका च मां नमस्कर्तुम् आगते। एतावदेव। अत्र कोपस्य कारणं किं वर्तते? एतयोः बन्धमोचनं किमर्थं कर्तव्यमिति चेत् उत्सवदिनेषु परिजनः बन्धनं नार्हति इति एते द्वे मया मोचिते। प्राज्ञा बन्धनमोक्षः कृतः इति कृत्वा कृतज्ञतया एते द्वे अपि मां नमस्कर्तुम् आगते। नमस्कृत्वा गच्छतः। अत्र तव कोपस्य कारणं किं वर्तते इति वक्तुमिच्छति राजन्। इरावती निपुणिके गच्छ, देवीं विज्ञापय, दृष्टो भवत्याः पक्षपातो ननु अद्य इति। ते द्वे अपि बन्धने निक्षिप्ते इति सन्देशं ग्रहीतवती, किन्तु इदानीं तयोः द्वयोः अपि मोक्षः जातः। एवञ्च मयि तव पक्षपातः अस्ति इति यत् चिन्तितं सः सम्यक् दृष्टः। वस्तुतः तव पक्षपातः मयि नास्ति इति ज्ञातं। तथा इति निपुणिका वदति। विदूषकः वदति, अहो अनर्थसम्पतितः बन्धन भ्रष्टो गृहकपोतो विडालिकालोके पतितः। अनर्थः सम्पतितः, गृहकपोतः, कपोतः इति पक्षिविशेषः, पारावतः। सः बन्धनात् मुक्तः, किन्तु समीपे एव बिडालः वर्तते। बिडालिका आलोके पतितः, तस्य का गतिः इति। निपुणिका वदति, भट्टिनी यदृच्छादृष्टया माधविकया आख्यातम् एवं खलु एतं निर्वृतम् इति। करणे तथैव। यदृच्छादृष्टा माधविका, स्वोद्देशं न दृष्टा, कथञ्चित् बै चान्स् इति कथ्यते, तथा अकस्मात् सा माधविका दृष्टा। सा उक्तवती, देव्या विदूषकस्य हस्तेन नागमुद्रिका प्रेषिता, तस्मात् ते द्वे विमोचिते इति करणे कथ्यते। उपपन्नं सर्वम्। अयमत्र ब्रह्मबन्धुना कृतः प्रयोगः। अतः वस्तुतः अयं विदूषकः सर्पेण न दष्टः, केवलं सर्पदर्शन अभिनयं कृत्वा राज्ञाः नागमुद्रिकां सम्पाद्य तां दर्शयित्वा अनयोः द्वयोः अपि बन्धनात् मोक्षः सम्पादितः अनेन।
अस्यैव प्रयोगः अयम्। इयम् अस्य विदूषकं दृष्ट्वा इयम् अस्य कामतंत्र सचिवस्य नीतिः। भवते यदि नीतिगतम् एकमपि अक्षरं पठेयं तदा गायत्रीमपि विस्मरेयम्। अस्य कामनीति सचिवस्य तन्त्रमिति वदसि, मया नीतेः एकम् अक्षरमपि न पठितम्। यदि नीतेः एकम् अक्षरमपि पठेयं तर्हि गायत्रीमपि विस्मरेयं, गायत्रीमन्त्रमपि विस्मरेयम्। कथं इदं राजा चिन्तयति, कथं नु खलु अस्मात् सङ्कटात् आत्मानं मोचयिष्यामि, अस्मिन् सङ्कटे कथम् आत्मानं मोचयिष्यामि, कः उपायः इति। तदा जयसेना शीघ्रं तत्र प्रविशति। देवा, कुमारी वसुलक्ष्मीः कन्दुकमनुधावन्ति, पिङ्गलवानरेण बलीयस्त्रासिता, अंकनिषण्णा देव्याः प्रवातकिसलयमिव वेपमाना नेदानीमपि प्रकृतिं प्रतिपद्यते। अग्निमित्रस्य पुत्री वसुलक्ष्मी, पुत्रः वसुमित्रः। इयं वसुलक्ष्मी तत्र अकस्मात् उद्यानवने गता, तत्र पिङ्गलवानरः कपिः सहसा तत्र उपस्थः, तस्मात् सा भीता, तस्याः कम्पः सततं जायते, देव्याः अंके शयिता, तथापि तस्याः कम्पः न विरमति, एतादृशी स्थितिः वर्तते तस्याः इति सा वदति। कष्टं कातरो बालभावः। इरावती तदा सर्वमपि कोपं विस्मृत्य परताम् आदिपुत्रः एनां सम्भावयितुं मास्याः सन्त्रासजनितः विकारः वर्धत। शीघ्रं पुत्र्याः रक्षणाय राजा तत्र गच्छतु, तस्याः बालिकायाः वेपः अतीव अधिकः मा भूत्, अहमेनां सम्भावयामि इति कृत्वा तत्र त्वरया गच्छति। विदूषकः, अरे वानरा, साधु कृतं त्वया, साधु रे पिङ्गलवानरः साधु, परित्रातः त्वया सङ्कटात् स्वपक्षः, तव पक्षे वयं स्तः, स्वपक्षः त्वया सङ्कटात् मोचितः, सङ्कटमोचनः। निष्क्रान्तौ राजा विदूषकश्च इरावती निपुणिका प्रतिहारी च। तदा मालविका वदति, सखी, देवीं चिन्तयित्वा वेपते हृदयं, न जाने अतः परं किम् अनुभवितव्यं भविष्यति इति। धारिणीं चिन्तयित्वा इदानीं सर्वः विषयः धारिण्यापि ज्ञातो भवति। इरावत्या ज्ञातः, धारिण्यापि दूतीद्वारा, सेविकाद्वारा सर्वं ज्ञातं भविष्यति। किम् अनुभवितव्यं, यथा इदानीं बन्धने सा मां क्षिप्तवती, तथा उत्तरत्र किं करिष्यति धारिणी इति न जानामि। तदा नेपथ्ये आश्चर्यम् आश्चर्यम्, अपूर्णे पंचरात्रे दोहदस्य मुकुलैः सन्नद्धः तपनीया शोकः, यावत् देव्यै निवेदयामि। मालविकया दोहदं कृतम् अशोकवृक्षस्य, सुवर्ण अशोकवृक्षस्य। तत्र धारिण्या किं प्रतिज्ञातं, यदि 5 दिनाभ्यन्तरे अयम् अशोकवृक्षः मुकुलितः भविष्यति तर्हि तुभ्यं तव अभिलाषं पूरयिष्यामि इति प्रतिज्ञातम् आसीत्। इदानीं 5 दिनानि न जातानि, ततः पूर्वमेव रक्ताशोकवृक्षे मुकुलानि सम्यक् सञ्जातानि। अपूर्णे पंचरात्रे दोहदस्य
मुकुलैः सन्नद्धः तपनीयः अशोकः यावत् देव्यै निवेदयामि इति तत्र उद्यानपालिका वदति। मुकुलावलिका च मालविका च एतादृशी वार्तां श्रुत्वा अतीव प्रहृष्टे। मुकुलावलिका वदति, आश्वसितु सखी सत्यप्रतिज्ञा देवी, तव भयं जातं धारिणी किं करिष्यति इति, किन्तु आश्वासनं लभस्व। किमर्थमिति चेत् अस्याः देव्याः प्रतिज्ञाः सर्वाः सत्याः भविष्यन्ति। तुभ्यम् उक्तवती, यदि अशोकः मुकुलितः भविष्यति तर्हि तव अभिलाषं पूरयिष्यामि, अतः चिन्ता मास्तु, आश्वासनं प्राप्नोति। तेन हि प्रमदवनपालिकायाः पृष्ठतो भवावः। तां प्रमदवनपालिकां गत्वा अशोकस्य मुकुलानि आवामपि पश्यावः, पृष्ठतो भवावः, तथा इति निष्क्रान्ति। एवं चतुर्थः अङ्कः पूर्णः भवति। मया चिन्तितम् अद्यैव पञ्चमाङ्कस्यापि कथा कथनीया इति, किन्तु समयः अवशिष्टः, अतः आगामिनि शनिवारे पञ्चमाङ्कस्य व्याख्यानं करिष्यामि।